श्री बाणलिंग स्तोत्रमारंभ। बाणलिंग महाभाग संसारात्राहिमां प्रभो नमस्ते उग्ररूपाय नमस्ते अव्यक्त योनये संसारकारिणे तुभ्यं नमस्ते सूक्ष्मरूपधृक् प्रमत्ताय महेन्द्राय कालरूपाय वै नमः। दहनाय नमस्तुभ्यं नमस्ते जगकारिणे भोगिनीं भोगकर्तेश मोक्षदात्रे नमो नमः। नमः कामाङ्गनाशाय नमः कल्मषहारिणे नमः विश्वप्रदात्रेश नमः विश्वरूपिणे। बाणस्य वरदात्रेश वारणस्य वधाय स रामस्यानुग्रहार्थाय राज्याय भरतस्य स। मुनीनां जगदात्रेश राक्षसानां क्षयाय स नमस्तुभ्यं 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 नमो नमः। ঐं दाहिका शक्तियुक्ताय महामाया प्रियाय स भक्तप्रियाय सर्वाय वैरीणां निग्रहाय स। परित्राणाय योगिनां कौलिकानां प्रियाय स कुलाङ्गनानां नाथाय कुलसाररताय स। कुलभक्ताय जगाय नमो नारायणाय स। मधुपान प्रमत्ताय योगेशाय नमो नमः। कुलनिन्दा प्रणाशाय कौलिकानां सुखाय स कुलयोगाय निष्ठाय शुद्धाय परमात्मने। परमात्मस्वरूपाय लिङ्गमूलात्मकाय स सर्वस्वराय सर्वाय शिवाय निर्गुणाय स। इत्युक्त्वा परमं गुह्यं बाणलिङ्गस्य शङ्कर यः पठेत् साधक श्रेष्ठ गाणपत्यं लभेत् सः। स्तवस्य प्रसादेन योगी योगित्वमाप्नुयात् राज्यार्थिनां भवेत् राज्यं भोगिनां भोग एव स। साधूनां साधनं देव कौलिकानां कुलं भवेत् यं जा कामयते मन्त्री तं तमाप्नोति लीलया। बाणलिङ्ग प्रसादेन सर्वमाप्नोति निश्चितम् किममुत्य कथयामीह सर्वं जानासि शङ्कर। महाभये समुत्पन्ने राजदारे वनानले देशान्तर भय प्राप्ते दस्युसौराग्निसङ्कुले। पठनात्स्तवराजस्य न भयं लभते कश्चित् बाणलिङ्गस्य माहात्म्यं सङ्क्षेपात् कथितं मया। अस्य श्रवणमात्रेण नरो मोक्षमवाप्नुयात् बाणलिङ्गं सदाराध्यं योगिनां योगसाधने। कौलिकानां कुलासारे पशूनां वैरिनिग्रहे वेदज्ञानां वेदपाठे रोगिणां रोगसंशये। यो यो नर साधने सर्वं तन्निष्फलं भवेत्। इति श्रीयोगसारे सर्वागमोत्तरे हर पार्वती संवादे बाणलिङ्गस्तोत्रं सम्पूर्णः।